ईप्सितं तदवज्ञानात् ईप्सितं तत् अवज्ञानात् ईप्सितं तत् अवज्ञानात् विद्धि सार्गलमात्मनः विद्धि सार्गलमात्मनः विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः प्रतिपत्नाति हि श्रेयः प्रतिपत्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः पूज्य पूजा व्यतिक्रमः पूज्य पूजा व्यतिक्रमः ईप्सितं तत् अवज्ञानात् विद्धि सार्गलम् आत्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः अत्र विद्धि जानीहि इत्यर्थः अवगच्छ इत्यर्थः किम् अवगन्तव्यं सार्गलम् अवगन्तव्यं सार्गलं नाम प्रतिबद्धं निरुद्धम् इत्यर्थः किं निरुद्धम् ईप्सितम् ईप्सितम् आत्मनः स्वस्य दिलीपस्य ईप्सितविषयः कः आसीत् ईप्सितविषयः पुत्रप्राप्तिः पुत्रप्राप्तिरेव तस्य ईप्सितविषयः आसीत् तदीप्सितं सार्गलं प्रतिबद्धं निरुद्धम् अवरुद्धम् आत्मनः ईप्सितं सार्गलं विद्धि अर्गलसहितं नाम इट् हस् बीन् चेन्ज्ड इट् हस् बीन् स्टाप्ड अर्गलो नाम सङ्गली सङ्गली अबौट् कटिप्का कामधेनु इति विद्धि कारणं किं तदवज्ञानात् तस्याः अवज्ञानात् अवज्ञानम् अवधीरणम् अवधीरणम् उदासीनत्वम् इत्यर्थः तस्याः अवज्ञानम् अपमाननम् इत्यर्थः तस्याः तदवज्ञानं तस्याः अवज्ञानं तस्मात् तस्याः अवज्ञानात् तदवज्ञानात् तदपमाननात् आत्मनः ईप्सितं सार्गलं विद्धि अत्र अर्थान्तरन्यासः कविः तत्र हेतुम् आह हि यस्मात् कारणात् पूज्य पूजा व्यतिक्रमः पूज्यस्य पूजा उल्लङ्घिता चेत् पूज्यस्य पूजार्हस्य पूज्यस्य नाम पूजार्हस्य अत्र पूज्यायाः कामधेनुः पूज्या तस्याः पूजा व्यतिक्रमः पूजोल्लङ्घनं पूज उल्लङ्घनम् इत्यर्थः व्यतिक्रमः नाम उल्लङ्घनं पूज्य पूजा व्यतिक्रमः श्रेयः प्रतिबध्नाति श्रेयः भाविश्रेयः श्रेयः नाम भाविश्रेयः श्रेयः नाम शुभ कल्याणम् इत्यर्थः कल्याणं शुभं प्रतिबध्नाति प्रतिहन्ति इत्यर्थः अवरोधयति इत्यर्थः अत्र कामधेनु पूज्या तस्याः पूजां न कृतवान् तस्याः पूजाम् अकृत्वा अग्रे लङ्घितवान् केन कारणेन अग्रे लङ्घितवान् ऋतुस्नातां स्मृत्वा ऋतुस्नातां स्वस्य भार्यां स्मृत्वा सा कामधेनु व्यतिक्रान्ता आसीत् तदवज्ञानात् तस्याः धेनोः अवज्ञानात् अपमानात् आत्मनः स्वस्य आप्तुमिष्टम् ईप्सितं मनोरथं सन्नन्तप्रयोगः आप्नोतेः सन्नन्तात् क्तः क्तान्तरूपम् ईप्सा ईप्सितम् ईप्सति ईप्सितम् ईकारस्य सार्गलं सप्रतिबन्धं विद्धि जानीहि तथा हि पूज्य पूजायाः व्यतिक्रमः अतिक्रमणं श्रेयः प्रतिबध्नाति इति अवैमि तदपध्यानात् यत्नापेक्षं मनोरथं प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः अत्र पाठभेदः अस्ति अवैमि जानामि वसिष्ठः वदति अवै तत्र विद्धि जानीहि इति तत्र मध्यमपुरुषे एकवचनं लोट् लकारस्य अत्र अवैमि इति लट्लकारस्य उत्तमपुरुष एकवचनम् अवैमि तदपध्यानात् अपध्यानं नाम अपमाननं तदपध्यानात् मनोरथं यत्नापेक्षम् अवैमि निरुद्धम् अवैमि इति वदति तत्र श्रेयः पूज्य पूजा व्यतिक्रमः श्रेयः
बध्नातिः तस्मात् मनोराज्यं पुत्रोत्पत्तिलक्षणं प्रयत्ने सव्यापेक्षं व्यापेक्षं नाम प्रोक्रास्टिनेशन् व्यापेक्षेण सह वर्तते इति सव्यापेक्षं पोस्टपोन्मेंट और नॉट गेटिंग डन इत्यर्थः नियमादिक अपेक्षम् अवगच्छामि तदीयात् कलुषदर्शनात् हेतोः अशुभेन चेतसा ध्यानात् यस्मात् अर्च्यस्य अर्चोल्लङ्घनं शुभतरं विघ्नयति शुभतरस्य विघ्नः भवति इत्यर्थः ईप्सितं तदवज्ञानात् विद्धिसार्गमात्मनः प्रतिबध्नाति श्रेयः पूज्यपूजा व्यतिक्रमः